ओम श्री महागणाधिपतये नमः। ओम प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतु आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञं वाग्देव्यै नमः। हरिः ओम तच्छिंयोरारुणीमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिघातु भेषजं सन्नो अस्तु द्विपदे शञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् सभूमिं विश्वतो भूत्वा अत्यधिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतं यच्च भव्यं ऊतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयित्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वन्यक्रामतु शासनानसने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञवतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्म शरद्दविः सप्तास्यासन् परिदयः त्रिसप्तसमिधः कृताः देवायध्यग्नं तन्वानाः अबध्नं पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारुषायश्चये तस्माद्यज्ञाः सर्वहुतः सम्भृतं वृषदाज्यं वसुगुस्तागुश्चक्रे वायव्यानम् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञाः सर्वहुतः रोक्षः समानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभयाततः गावो जज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं यददुः कतिधा व्याकल्पयन् मुखं किमस्य कौ बाहु का ऊरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शेष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदन्यधास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानामृत यः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिवीरसाच्च विश्वकर्मणः संवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानामृतयः भवति नान्यः पन्था विद्यते यनाय
प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनीषान अमुं मनीषान सर्वं मनीषान ॐ तच्छंयोरारुणीमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तु द्विपदे शङ्खचतुष्पदे ॐ शान्ति शान्ति शान्ति।